ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यं ग्रन्थं पठन्तः स्मः। अस्य ग्रन्थस्य स्वरसञ्चारप्रकारः इत्याख्यं प्रकरणम् अस्माभिः पठितं। तत्र इतः पूर्वं यद्यपि अस्माभिः स्वरविषयिणी चर्चा कृता, तिङन्तस्वरप्रकरणमपि उपसंहृतमासीत्। तत्र वेदमन्त्रेषु तावत् स्वरसञ्चारप्रकारः कथं भवति इति अग्निमीळे पुरोहितम् इत्यादि मन्त्रमादाय ग्रन्थकारेण तत्र स्पष्टता कृता। यद्यपि अयं स्वरसञ्चारः अस्माभिः तत्र पूर्वमपि प्रकरणेषु कृतः एव, परन्तु मन्त्रेषु कथं सञ्चारः अवगन्तव्यः इति क्रमशः अग्निमीळेति मन्त्रस्य एकमेकमपि पदमादाय ग्रन्थकारः बोधितवान्। ततः अन्ते उक्तवान्, इत्थं वैदिकशब्दानां दिङ्मात्रमिह दर्शितं तदस्तु प्रीतये श्रीमद्भवानी विश्वनाथयोः इति स्वरप्रक्रिया, तत्र वैदिकस्वरप्रक्रिया अत्र उपसंहृता। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। स्वरितत्वमिति स्वरितो वानुदात्त इत्यनेन ऋत्विगिति ऋतावुपपदे यजेः किन् ऋत्विगित्यनेन वचिस्वपि इति सम्प्रसारणम् नव्विषयस्येति इसन्तवर्जितस्य नित्यनपुंसकस्य आदिरुदात्तः इति सूत्रार्थः इति तत्र अस्माभिः पठितम्। इति एतावत्पर्यन्तः व्याख्याभागः अपि पठितः। एकः एव पाठः अस्य स्वरसञ्चारप्रकरणस्य प्रवृत्तः अभूत्। अपि च वस्तुतः विगतपाठे एव अष्टाध्याय्याः सर्वाणि सूत्राणि च पठितानि अभूवन्। अष्टाध्यायीग्रन्थः सम्पन्नः अभूत्। अष्टाध्याय्यां यानि सर्वाणि सूत्राणि सन्ति तानि अस्माभिः कौमुदीक्रमेण पठितानि। इदानीं वयं पाणिनेः आचार्यस्य ग्रन्थान्तरस्य पठनं कुर्मः। लिङ्गानुशासनम् इति ग्रन्थः भवति कौमुद्यां। स एव ग्रन्थः अत्र अग्रे उपस्थापितः वर्तते। तत्र पाणिनीयपञ्चाङ्गं प्रसिद्धं भवति खलु। यथा तद् धातुपाठः, सूत्रपाठः, गणपाठः, तत्र लिङ्गानुशासनं पाणिनीयशिक्षा, तत्रैव अस्यापि अन्तर्भावः अत्र द्रष्टव्यः भवति। पाणिनिना तावत् लिङ्गविधानम् अष्टाध्याय्यामपि तत्र कृतं वर्तते। यथा स्त्रियां तिन्, ततश्च सनपुंसकम् इत्यादिकम्। परन्तु अयमपि ग्रन्थः विरचितः अत्रापि विशेषेण लिङ्गम् आदाय एव व्यवस्था उक्ता वर्तते। अतः लिङ्गानुशासनम् इति योऽयं ग्रन्थः, सः ग्रन्थः षड्भिः प्रकरणैः विभक्तः भवति। तत्र षट् अधिकाराः भवन्ति। स्त्रीलिङ्गाधिकारः, पुल्लिङ्गाधिकारः, नपुंसकलिङ्गाधिकारः, स्त्रीपुंसाधिकारः, पुंनपुंसकाधिकारः, अवशिष्टलिङ्गाधिकारश्च इति तथा अत्र विभागः कृतः वर्तते। एतेन विभागेन वयम् अत्र पठिष्यामः अग्रे। तत्र
अयं ग्रन्थः पाणिनिकृतः इत्यत्र विप्रतिवादः वर्तते। नाम सूत्रशैल्यां कश्चन भेदः भवति इति केचन कथयन्ति। नाम यथा अष्टाध्याय्यां सूत्राणि कृतानि, यथा शैली तत्र भवति तथा अत्र नास्ति। पुनश्च अष्टाध्याय्यां सर्वमपि लिङ्गं न निर्दिशेत्। नाम लिङ्गनिर्देशः तत्र स्त्रियाङ्क्तिन् इत्यादिकं यत् कृतवान् अस्ति तत्र न कुर्यात्, एकत्रैव लिङ्गनिवेशं कुर्यात् लिङ्गानुशासने इत्याख्ये ग्रन्थे। परन्तु अत्र तदेव विमतं वर्तते। केचन पाणिनिना एव कृतः अयमपि ग्रन्थः इति कथयन्ति, केचन तु तथा न, तदुत्तरवर्तिना केनचन रचितः अयं ग्रन्थः इति केचन वदन्ति। अस्तु, तत्र अयं वादः अथवा विवादः पूर्वोत्तरपक्षादिकमत्र भवितुमर्हति। क्वचित् समर्थनम् अपि भवितुमर्हेत्, क्वचित् अस्य नाम तेन न रचितं लिङ्गानुशासनम् इत्यपि विनिगमकानि स्युः नाम। परन्तु लोके यथा पाणिनीपञ्चाङ्गम् इति प्रसिद्धमिति कृत्वा वयं पाणिनिना विरचितः अयं ग्रन्थः इति बुद्धिं कृत्वा अस्य ग्रन्थस्य पठनं कुर्याम। यतः मुख्यः विषयः अस्ति विषयावबोधः भवेत्। लिङ्गानुशासनमिति ग्रन्थः व्याकरणजगति प्रसिद्धः अस्ति, अतः अस्य अत्र विषयावबोधः कर्तव्यः इति अस्माकम् उद्देश्यं मुख्यतया भवतु। अपि च तत्र व्याख्याभेदः अपि अत्र अस्माभिः लक्ष्यते। नाम व्याख्याभेदः नाम एतावता अस्माभिः आरम्भः कृतः, नाम ग्रन्थस्य आरम्भः कृतः आसीत् बालमनोरमा व्याख्यया, वासुदेवदीक्षितविरचिता। ततः वैदिकस्वरप्रकरणयोः व्याख्यायै जयकृष्णमहोदयः आश्रितः, तेन रचिता सुबोधिनी व्याख्या पठिता। ततः अधुना तु न तु अत्र बालमनोरमा अस्ति, न च अत्र सुबोधिनी अस्ति। अधुना या व्याख्या अस्माभिः अत्र आश्रियते सा व्याख्या अस्ति भैरवीचन्द्रकला व्याख्या। भैरवीव्याख्या इत्यपि वक्तुं शक्नुमः। तस्याः एव नामान्तरं चन्द्रकला इति व्याख्या भवति। कश्चन विद्वान् भैरवमिश्रवर्यः तेन एषा व्याख्या कृता वर्तते। अन्ते वदति तत्र नाम इति श्रीमदनन्तकल्याणसद्गुणनिधानाखिलपण्डिता सार्वभौमभूमण्डलसञ्चारी विमलतरानवद्य यशः पार्वण पीयूषभान् भानु अगस्त्य कुलवंशावतंस श्रीमद्भगवत् देवमिश्रात्मजः भैरवमिश्रप्रणीतं देवमिश्रात्मजभैरवमिश्रप्रणीतं लिङ्गानुशासनव्याख्यानं सम्पूर्णमिति। तर्हि संस्कृतजगति कश्चन विद्वान् जातः भैरवमिश्रः, तेन महोदयेन अस्य लिङ्गानुशासनस्य व्याख्या कृता वर्तते। भैरवी व्याख्या एषा अथवा चन्द्रकला व्याख्या एषा भवति। अतः इदानीं व्याख्यान्तरम् अस्माभिः अत्र ग्राह्यं वर्तते इति। तर्हि अधुना वयं तावत् अस्य लिङ्गानुशासनस्य तत्रापि प्रथमः यः अधिकारः अत्र अस्ति तस्य आरम्भं कुर्मः। अस्य प्रथमस्य स्त्र्यधिकारस्य प्रथमः पाठः अस्माकं क्रमे अधुना तावत् आरब्धः भवति। ग्रन्थं पश्यामः। तत्र सर्वादौ उपरि तदेव लिखितं
भैरवमिश्रकृतव्याख्यासंवलिता सिद्धान्तकौमुदी नाम अधुना या सिद्धान्तकौमुदी अस्ति सा भैरवमिश्रकृतव्याख्यासंवलिता वर्तते। यतः कौमुद्याम् इदं प्रकरणं निवेशितं वर्तते इति कृत्वा कौमुद्याः एव अयं भागः भवति लिङ्गानुशासनम् अग्रे च विद्यमानं प्रकरणम्। अग्रे पाणिनीयशिक्षा अस्ति, ततः गणपाठः अस्ति। पाणिनीयशिक्षां तु वयं पठिष्यामः, गणपाठः तु अस्माभिः तत्र तत्र सूत्रेषु पठित एव। अस्तु, तर्हि ततः लिङ्गानुशासनम् इति उच्यते। तदनन्तरं स्त्र्यधिकारः इत्युच्यते। इदानीम् अत्र आरम्भः भवति। प्रथमं सूत्रम् अस्य स्त्र्यधिकारस्य लिङ्गानुशासने विद्यमानस्य स्त्र्यधिकारस्य प्रथमं सूत्रं पठनीयमस्ति। प्रथमं सूत्रं लिङ्गम् इति, तदनन्तरं स्त्री, द्वितीयं सूत्रं स्त्री इति च वर्तते। समीचीनं। कथयति अधिकारसूत्रे एते अधिकारसूत्रे वर्तेते इति। व्याख्याता अपि मङ्गलं करोति, श्रीः इत्युक्त्वा, श्रीः इति उक्त्वा ततः कथयति मूले अधिकारसूत्रे एते इति मूले उक्तम् इति भावः। कथयति उभयोः अधिकारसूत्रत्वेपि लिङ्गम् इति आशास्त्रसमाप्तेः द्वितीयस्तु ताराधारा इति यावदिति विवेकः। सम्यक्। ताराधारेत्यादिसूत्रमग्रे आगमिष्यति, तावत् पर्यन्तं तत्र स्त्र्यधिकारः अन्तर्भवति इति भावः। ताराधाराद्योत्सनादयश्च इति स्त्रीलिङ्गे भवति, तत्र वक्ष्यते। अन्तिमं सूत्रम् अस्य अधिकारस्य वक्ष्यते। लिङ्गं तु सर्वस्मिन्नपि तत्र अस्मिन् लिङ्गानुशासनाख्ये शास्त्रे अधिकारः प्रवर्त्स्यति। सम्यक्। अग्रे कथयति अत्रापि लिङ्गं शास्त्रीयं प्रागुक्तमेव विवक्षितम् इति। नाम शास्त्रीयं यद् लिङ्गं वर्तते, इतः प्राक् यद् उक्तं वर्तते, नाम लिङ्गव्यवस्था या यत्किञ्चित् लिङ्गव्यवस्था या अष्टाध्याय्यां कृता वर्तते, तादृशं शास्त्रीयं लिङ्गमेव अत्र गृहीतं भवति। तच्चार्थनिष्ठं तच्छब्दप्रतिपाद्यं, नाम अर्थनिष्ठं भवति, तच्छब्दप्रतिपाद्यं नाम तस्य शब्दस्य नाम यत् शब्दसम्बद्धं तल्लिङ्गं भवति तत् शब्देन प्रतिपाद्यं भवति। सम्यक्। ततः तत्रायं विशेषः शब्दशक्तिस्वभावेन कस्यचित् सर्वलिङ्गप्रतिपादकता, कस्यचित् शब्दस्य इति भावः। शब्दे विशिष्टा काचित् शक्तिः भवति, तच्छक्तिबलात् कस्यचित् सर्वलिङ्गप्रतिपादकता भवति। नाम एकः कश्चन शब्दः तादृशीं विशिष्टां शक्तिम् आवहति यत् सर्वस्यापि लिङ्गस्य प्रतिपादनं तत् करोति। यथा तटशब्दविषये अस्माभिः श्रुतमासीत् खलु पूर्वं, तटः तटी तटम्। अग्रे कथयति कस्यचित् एकलिङ्गप्रतिपादकता, एवं खलु। कश्चन शब्दः वर्तते, तस्य एकमेव लिङ्गं भवति, लिङ्गान्तरे सः शब्दः न भवति इति। समीचीनं। ततः अग्रे कथयति कस्यचित् द्विलिङ्गयुक्तार्थप्रतिपादकता चेति। कश्चन शब्दः अस्ति, सः तत्र लिङ्गद्वयस्य अर्थस्य प्रकटनं करोति इति। अग्रे यद्यपि शब्दानाम् अर्थानां च तत्र आनन्त्यात् प्रातिस्विकरूपेण तेषां ज्ञानं योगिनां युक्तयुञ्जानत्वेन व्यवहारयोग्यानामेव सम्भवति, न त्वस्मदादीनाम् अज्ञानां। तथापि अस्मदाद्युद्देशेन शास्त्रवृत्तेर्यथा लघुनोपायेन अस्मदादीनां ज्ञानं सम्भवेत्
तदाह ऋकारान्ताः इत्यादिना नाम सूत्रम् अग्रे पठति। कः अभिप्रायः अहं वदामि, पश्यन्तु। पङ्क्तिं पुनः आरम्भात् पश्यामः। यद्यपि शब्दानाम् अर्थानां च आनन्त्यात् नाम आनन्त्यम् अनन्ताः शब्दाः इह समाप्नुवन्ति अथवा एतावन्तः वर्तन्ते इति वक्तुं न शक्नुमः। अपि च आनन्त्यात् प्रातिस्विकरूपेण नाम प्रातिस्विकरूपं नाम असाधारणरूपं प्रातिस्विकरूपेण तेषां ज्ञानं नाम शब्दानाम् असाधारणं रूपं भवति। अत्र किञ्चित् दार्शनिकी दृष्टिः अपि भवति। शब्दः नाम ध्वनिरूपः वा वर्णरूपः वा लेख्यमानः अस्ति स एव न, तस्य अवान्तरः स्फोटाख्यः नाम ध्वनिरूपस्य शब्दस्य उत्पादकः स्फोटाख्यः यः शब्दः अन्तः वर्तते तस्य तु प्रातिस्विकत्वं नाम असाधारणत्वं भवत्येव इति कृत्वा तेषां ज्ञानं कथयति अग्रे, तेषां ज्ञानं योगिनां भवति। युक्तयुञ्जानत्वेन व्यवहारयोग्यानामेव तत्र युक्तयुञ्जानत्वं तेषां भवति। युक्ताः शब्दाः युञ्जानाः अथवा प्रयुक्ताः ये शब्दाः सन्ति ते युक्त्याः तैः गृह्यन्ते अथवा साक्षात् क्रियन्ते। एतादृशी युक्तिः योग्यता च काचित् भवति। व्यवहारयोग्यानामेव सम्भवति नाम ते ये व्यवहारयोग्याः योगिनः वर्तन्ते येषां योगशक्तिः भवति तेषामेव शब्दानाम् अर्थानां सर्वेषामपि ज्ञानं भवति। न त्वस्मदादीनाम् अज्ञानं, वयं तु सामान्याः अज्ञाः। समग्रकौमुदी अधीता, समग्राणि सर्वाणि शास्त्राणि अधीतानि, अतः वयं सर्वज्ञत्वं नार्हामः। यतः सर्वज्ञाः तु ये साक्षात्कारस्थितौ ईश्वरेण एकत्वं प्राप्नुवन्ति तादृशाः योगिनः एव भवितुमर्हन्ति, ईश्वरो वा भवितुमर्हति। कथयति तथापि अस्मदाद्युद्देशेन नाम अस्मदादयः अपि सामान्यतया वा तत्र शास्त्रे लिङ्गव्यवस्थां जानीयुः तदेव कथयति। शास्त्रवृत्तिर्यथा लग्नोपायेन अस्मदादीनां ज्ञानं सम्भवेत्, अस्माकमपि तत्र शब्दज्ञानं शब्दलिङ्गज्ञानं सम्भवेत्, तदर्थम् अत्र अयं ग्रन्थः कृतः वर्तते इति कृत्वा अत्र अग्रे सूत्राणि पठ्यन्ते, सूत्रारम्भः क्रियते इति भैरवमिश्रवर्यः उपोद्घातत्वेन इमानि वच्चांसि अत्र उक्तवान् अस्ति। अपि च अग्रिमसूत्रारम्भात् पूर्वं विषयः एकः अन्योपि वक्तव्यः। सर्वात्मना निर्णयः लिङ्गानुशासन नाम सर्वेषामपि शब्दानां सर्वविधानामपि लिङ्गानां सर्वविधानि यानि लिङ्गानि वर्तन्ते तेषां लिङ्गनिर्धारणं लिङ्गानुशासनाख्यग्रन्थेन वा पाणिनीय अष्टाध्याय्या वा अथवा पाणिनीयपञ्चाङ्गेन वा अथवा कोशैः वा सर्वात्मना कर्तुं नैव शक्यते। तत्र महाभाष्यकारैः स्वयमेव उक्तं वर्तते, लिङ्गमशिष्यं लोकाश्रयत्वात् लिङ्गस्य। लिङ्गम् अशिष्यं वर्तते, अस्य अनुशासनं कर्तुं न शक्यते। यतः लिङ्गज्ञानं तत्र अथवा लोकाश्रयत्वेन लिङ्गस्य तत्र निर्धारणं क्रियते। नाम लोके यथा लिङ्गं व्यवह्रियते कस्यचित् शब्दस्य तथा एव तस्य लिङ्गं गृहीतुं शक्यते। लोकः अपि तथा नाम कश्चन न्यूने परिधौ अन्तर्भवति इति नास्ति। नाम लोकः नाम संस्कृतलोकः अत्र विवक्षितः भवति। अतः लोके यथा लिङ्गव्यवस्था भवति सापि लिङ्गव्यवस्था अत्र गृह्यते। अतः सर्वस्यापि शब्दस्य अत्र लिङ्गव्यवस्था लभ्येत इति अपि नास्ति। अयञ्च विषयः अस्माभिः असकृत् तत्र मूले अपि पठितः विचारितः अपि। तत्तत् शब्दस्य लिङ्गं लोकात् स्वीक्रियते, लोकात् लिङ्गज्ञानम् आदाय तत्र लिङ्गव्यवस्था क्रियते। समीचीनम्।
एवं तर्हि वयम् अग्रिमं सूत्रं पठामः। तृतीयं सूत्रं भवति। व्याख्याता तत्र सूत्रं प्रति इङ्गितं करोति उक्त्वा ऋकारान्ताः इत्यादिना सूत्रं तत्र मूले द्रष्टव्यं। तत्र ऋकारान्ता मातृदुहितृस्वसृपोतृननान्दरः। ऋकारान्ताः मातृदुहितृस्वसृपोतृननान्दरः इत्यस्ति। लिङ्गम् इति अधिकारः, स्त्री इति च अधिकारः अनुवर्तते एव। समीचीनम्। अतः तत्र पदपरिचयः आदौ प्राप्तव्यः। ऋकारान्ताः इति प्रथमाविभक्तेः बहुवचनान्तं पदं भवति। मातृदुहितृस्वसृपोतृननान्दरः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। माता च, दुहिता च, स्वसा च, याता च, ननान्दा च एतेषाम् इतरेतरयोगद्वन्द्वः प्रकृते भवति। समीचीनं। तर्हि मातृदुहितृस्वसृपोतृननान्दृ इति पञ्चशब्दाः अत्र पठिताः वर्तन्ते। एतेषाम् अग्रे तत्र सूत्रार्थः उच्यमानः वर्तते। ऋकारान्ताः एते पञ्चैव स्त्रीलिङ्गाः। एते पञ्च एव अत्र स्त्रीलिङ्गे भवन्ति ऋकारान्ताः शब्दाः इत्युच्यते। समीचीनम्। इत्येव सूत्रस्य अर्थः। लिङ्गनिर्धारणं जातम्, अर्थः जातः इत्येव। एवमेव च अस्माभिः अग्रे अपि अत्र पठनीयमस्ति। समीचीनं। तत्र इदानीं व्याख्याता किं कथयति तदपि पश्यामः। स्त्रीति पदम् एषु सूत्रेषु सम्बध्यते। सम्यक्। तच्च भावनिर्देशेन स्त्रीत्वपरं नाम स्त्रीत्वं भवति इति भावः। तस्य लिङ्गपदेन बहुव्रीहि समासे स्त्रीलिङ्गता स्त्रीलिङ्गाः इति मूले उक्तं खलु पञ्चैव स्त्रीलिङ्गाः नाम स्त्रीलिङ्गं येषां ते स्त्रीलिङ्गाः इति कथयति। सामानाधिकरणेन व्यवहारः सम्यक्। अग्रे कथयति मात्रादिशब्दानां विशेषतः उपादानात् पञ्चेति लब्धं नाम ग्रहणात्। उपादानात् नाम ग्रहणात्। एते शब्दाः गृहीताः अत्र सूत्रे वर्तन्ते। अतः पञ्च इति अत्र लब्धं भवति। सम्यक्। अवधारणस्य तु यथा लाभः तं प्रकारमाह नाम एते पञ्च अत्र नाम यथा अत्र लाभः नाम प्राप्तिः जाता वर्तते। कस्य? अवधारणस्य। नाम एते पञ्च एव भवन्ति एवं खलु। अतः कथमत्र लाभः जातः अस्ति तं प्रकारम् इतोपि विवृणोति, कथयति। किं? स्वस्रादिपञ्चकस्यैवेति मूले पश्यामः। तत्र उक्तं अग्रे अपि कथयन्नस्ति व्याख्याता ङीप् निषेधेनेति। मूले पश्यामः स्वस्रादिपञ्चकस्य एव ङीपनिषेधेन कर्तृत्यादेः ङीपा ईकारान्तत्वात् इति कथयति। नषट्स्वस्रादिभ्यः व्याख्याता नषट्स्वस्रादिभ्यः इति सूत्रेण ङीपो निषेधेन एवं खलु। तत्र स्वस्रादयः ये वर्तन्ते तेभ्यः ङीपः निषेधः कृतः वर्तते। इदं सूत्रमस्माभिः पूर्वं पठितं वर्तते। तत्र स्वसृ दुहितृ ननान्दृ यातृ मातृ तिसृ चतुसृ एते शब्दाः आसन्। आहत्य सप्त इमे आसन् खलु। अतः स्वस्रादयः ते पूर्वं पठिताः एव वर्तन्ते। आं तर्हि मूले किमुक्तं स्वस्रादिपञ्चकस्य एव ङीप् निषेधेन एतेषामेव ङीप् निषेधः कृतः वर्तते। अपि च पञ्चकस्य इति कथयन्नस्ति नाम तिसृ अपि च चतुसृ इति द्वाभ्यां ङीप् निषेधः यः उक्तः वर्तते तत्र तद्विषये अत्र चर्चां न कुर्वन्नस्ति। किमर्थं नाम तेषां परिगणनं न कुर्वन् वर्तते। पञ्चकस्य इत्येव किमर्थं वदन्नस्ति। द्वयोः तिसृ चतुसृ इत्यनयोः ग्रहणं कुतः न क्रियमाणं वर्तते तद् अचिरेण वक्ष्यते। ङीपो निषेधेन कर्तृत्यादेरिति अग्रे कथयति कर्तृत्यादेः ङीपा ईकारान्तत्वात् इति। नाम तर्हि कर्तृशब्दः अपि अस्ति खलु, पठितृशब्दोऽपि अस्ति खलु। एवमेव त्रिजन्ताः तृणन्ताः वा शब्दाः ये वर्तन्ते तेभ्यः अपि स्त्रीलिङ्गं तेभ्योऽपि भवत्येव खलु इति चेत् कथयति
ङीपा ईकारान्तत्वात् नाम तत्र तु ऋन्नेभ्यो ङीप् इति ङीप् विहितः भवति, अतः ईकारान्तत्वं तथा तत्र भवति तत्र, अतः तस्य ईकारान्तत्वात् स्त्रीत्वव्यवस्था अस्ति एवं खलु। परन्तु मूलतः ये ऋकारान्ताः शब्दाः वर्तन्ते ते एते पञ्च एव वर्तन्ते, अतः एते स्त्रीलिङ्गे भवन्ति इति विशेषेण अत्र ऋकारान्तानां परिगणनं कृतं वर्तते। सम्यक् व्याख्याता कथयति कर्तृत्यादेः इति। अनेन कर्तृपदेन यौगिकाः शब्दाः ऋकारान्ताः परिग्राह्याः, नाम सूत्रेण ये सिद्ध्यन्ति ते परिग्राह्याः, नाम कृधातोः त्रिच् प्रत्ययः सति कर्तृशब्दः यः भवति, यः विशेष्य निघ्नः भवति, त्रिषु अपि लिङ्गेषु यः भवति, रूढस्य क्रोष्ट्रुप्रभृतिशब्दस्य आदिना परिग्रहः इति। एवं खलु तत्र कर्तृत्यादेः आदिग्रहणं कृतं खलु, अतः क्रोष्ट्रुप्रभृतिशब्दस्य शब्दस्य आदिना परिग्रहणं, सूत्रे आदि इति शब्दग्रहणेन तस्य परिग्रहः भवति इति भावः। अग्रे न च सप्तैव इति वक्तव्ये पञ्च एव इति नियम अनुपपत्तिः इति वाच्यं, यतः स्वस्रादयः तु सप्त वर्तन्ते, तिसृ चतुस्रु इत्यपि तत्र पठितं वर्तते, अतः पञ्चैव इति नियमः यः मूले कृतः वर्तते, कः स्वस्रादिपञ्चकस्य एव इति नियमस्य अनुपपत्तिः जायते, नाम अयं नियमः नोपपद्यते, सप्त इति वक्तव्यं, स्वस्रादिसप्तकस्य इति न वक्तव्यं। कुतः कथयति आदेशत्वानाक्रान्ताः पञ्च एव इत्यर्थात्, नाम आदेशत्व अनाक्रान्ताः, नाम आदेशत्वेन येन लब्धाः भवन्ति तादृशाः तु एते पञ्च एव वर्तन्ते, नाम मूलतः ऋकारान्ताः एते शब्दाः ये वर्तन्ते। उक्तं खलु मूले, किं पश्यन्तु, तिसृचतस्रोस्तु स्त्रियाम् आदेशतया विधाने अपि प्रकृत्योस्त्रिचतुरोः ऋदन्तत्वाभावात्, नाम तिसृ इति तु आदेशः वर्तते, चतस्रु इति चापि आदेशः वर्तते। मूलतः तयोः शब्दयोः ऋकारान्तत्वं नास्ति, मूलतः तु तिसृशब्दस्य त्रि इति इकारान्तता वर्तते, चतस्रु इति तिसृ इति आदेशस्य त्रि इति इकारान्तता वर्तते, चतस्रु इति आदेशस्य चतुर् इति रेफान्तता वर्तते। सम्यक् कथयति आदेशतया विधानेपि प्रकृत्योः त्रिचतुरोः ऋदन्तत्वाभावात्, नाम ऋदन्तत्वं तयोः नास्ति इति कृत्वा प्रकृतिऋकारान्ताः मात्रादयः पञ्च एव ग्राह्याः स्त्रीलिङ्गे भवन्ति इति भावः। इदानीं व्याख्याता किं कथयन् अस्ति इति पश्यामः। यद्यपि भाष्यसम्मते त्रिज्वतक्रोष्टुः इत्यादि त्रिसूत्र्याः, सूत्रमस्ति खलु, त्रीणि सूत्राणि सन्ति खलु तत्र, त्रिज्वतक्रोष्टुः स्त्रियाञ्च विभाषा तृतीयादिष्वचि तत्सर्वं सूत्रत्रयमपि अस्माभिः पठितं वर्तते। कथयति यद्यपि भाष्यसम्मते त्रिज्वतक्रोष्टुः इत्यादि त्रिसूत्र्याः प्रयोगनियमार्थत्वपक्षे स्त्रियां प्रवर्तमानस्य क्रोष्टृशब्दस्य आदेशत्वानाक्रान्तत्वं, नाम आदेशत्वं न भवति, तथापि परिनिष्ठिते शब्दे अयम् ईकारान्तः एव प्रयुज्यते इति भावः, ऋकारान्तत्वेन न प्रयुज्यते इति भावः, परिनिष्ठितः अग्रे व्यवहारे यदा तस्य प्रयोगः भवति। अतः पञ्च एव अत्र ग्राह्याः इति कथयति इत्यस्ति। समीचीनम्। अग्रिमसूत्रं प्रति अथवा अग्रिमसूत्रस्य आरम्भात् पूर्वं तत्र एतद् अवतरणिकारूपेण अग्रिमं वाक्यम् उच्यमानं वर्तते व्याख्यात्र। ऋकारान्ताः मातृत्यादिसूत्रविशेषस्तु सम्पन्नः। किं कथयति उणादयो बहुलम् इति सङ्गृहीतसाधुत्वकानां केषां शब्दानाम् एवं खलु, अथवा तदन्त उणादिप्रत्ययान्तानां, प्रत्ययाः अत्र वस्तुतः अवगन्तव्यः, साधुत्वं तु शब्दस्य भवत्येव खलु,
व्युत्पन्नत्वं शास्त्रान्तरे प्रसिद्धमिति, नाम तेषां व्युत्पन्नत्वम्, उणादयः व्युत्पन्नानि प्रातिपदिकानि इति शास्त्रान्तरे, नाम अष्टाध्यायी इत्याख्ये शास्त्रे प्रसिद्धम् अस्ति एव इति कृत्वा उणादयो बहुलम् इत्यादिकम् उच्यते खलु। उणादीन् आदाय अस्माभिः बहुत्र बहुविधः विचारः सिद्धान्तपरतया अपि कृतः खलु। प्रसिद्धमिति तदभिप्रायेण आह, तदभिप्रायेण प्रकृते कथयति। किं कथयति? अन्यो इत्यादि, नाम अग्रे अग्रिमः शब्दः प्रकृते अग्रिमं सूत्रं प्रकृते भवति, चतुर्थं सूत्रम् अन्यो प्रत्ययान्तो धातुः इत्यस्ति। सम्यक्। अस्य सूत्रस्य पदच्छेदमादौ पश्यामः। तत्र अन्यो प्रत्ययान्तः इति प्रथमाविभक्तेः एकवचनान्तं पदं भवति। धातुः इति अपि प्रथमाविभक्तेः एकवचनान्तमेव भवति। तत्र सूत्रस्य तत्र पदपरिचयः प्राप्तः। विग्रहं पश्यामः। अनिश्च ऊश्च अन्यू इतरेतरयोगद्वन्द्वः भवति, एवं खलु। अन्यौ च एतौ प्रत्ययौ च अन्यौ प्रत्ययौ कर्मधारयः भवति। अन्यौ प्रत्ययौ अन्ते यस्य सः अन्यौ प्रत्ययान्तः। सम्यक्। एवञ्च इतरेतरयोगद्वन्द्वकर्मधारय गर्भबहुव्रीहिः अत्र भवति। सम्यक्। इतरेतरयोगगर्भकर्मधारय गर्भबहुव्रीहिः भवति। अस्तु। ततः अधिकारद्वयं तु सर्वत्र स्मर्तव्यमेव, लिङ्गं स्त्री इति। सम्यक्। सूत्रस्य अर्थः द्रष्टव्यः। अनिप्रत्ययान्तः उ प्रत्ययान्तश्च धातुः, नाम तादृशः धातुः यस्य अन्ते अनि इति प्रत्ययः भवति, एवं खलु। अपि च उ इति प्रत्ययः भवति, स्त्रियां स्यात्। सम्यक्। स्त्रियां तद्भवति इति भावः। नाम तादृश यस्मात् धातोः एतत् प्रत्ययद्वयं विहितं भवति, तत्र तादृशस्य प्रकृतिप्रत्ययसमुदायस्य यल्लिङ्गं भवति तत् स्त्रीलिङ्गं भवति इति भावः। अवनिः इति अस्ति। व्याख्याता कथयति अर्तिसृधृभ्यः न, तथा न, अर्तिसृधृधम्यम्यश्ववितृभ्यो निः। तत्र द्वितीयपादे इदं सूत्रं पठितं, चतुरधिकं शततमं सूत्रम् उणादिषु अस्माभिः। समीचीनम्। एतेन सूत्रेण अवरक्षणे इति धातोः अनि इति प्रत्ययः भवति। अव अनि, अवनि इति शब्दः सिद्धः भवति। प्रकृतसूत्रेण अन्यो प्रत्ययान्तो धातुः इत्यनेन स्त्रीलिङ्गता च अस्य शब्दस्य भवति। उ प्रत्ययान्तस्य उदाहरणमस्ति चमूः इति। तत्र कथयति व्याख्याता कृषिचमित्तनिधनिसर्जिभ्य ऊः इत्यूः। उणादिषु प्रथमे पादे अशीतितमं सूत्रमिदम् अस्माभिः पठितमासीत्। अतः चम धातोः उ प्रत्ययः सति चमू इति सिद्ध्यति। चमूः इति चमू इति यः शब्दः अयं सः स्त्रीलिङ्गे भवति। ऊकारान्त स्त्रीलिङ्गशब्दः वधू इति यतः भवति तद्वद्रूपाणि अत्र भवन्ति। अग्रे कथयति द्यूः। तत्र द्यूः यद्यपि उक्तं वर्तते मूले अस्ति खलु। प्रत्युदाहरणविचारः अयमारब्धः वर्तते व्याख्यात्रापि। मूले उक्तं खलु प्रत्ययग्रहणं किं देपयतेः क्विप् द्यूः इति। तत्र पकारः किञ्चित् दोषः जातः वर्तते। देव इति अस्ति, प नास्ति, व अस्ति। देवयतेः क्विप् द्यूः, नाम दिवधातोः
क्विप् विधीयते, ततः द्यु इति शब्दः सिद्धः भवति। व्याख्याता कथयति अत्र वकारस्य छोः षूडनुनासिके च इत्यूठ् एतेन ऊठ् इति भवति इति भावः। अतः द्यु शब्दः सिद्धः भवति। नाम अत्र यः ऊ अस्ति, द्यु इति आगतः, सः ऊठ् इति आदेशभूतः अस्ति, प्रत्ययः नास्ति सः। प्रत्ययग्रहणाभावे तु यः कोऽपि ऊकारान्तः गृहीतः भवति स्म तस्य तत्र नाम स्त्रीलिङ्गता न भवति, अपि तु तत्र विशेष्यलिङ्गता, विशेष्यनिघ्नता अथवा विशेषानुसारं लिङ्गता अस्य शब्दस्य भवति इति भावः। अतः प्रत्ययग्रहणं कृतं। तदेव च उक्तं मूले विशेष्यलिङ्गः कः, द्युशब्दः इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र सूत्रं भवति, व्याख्याता इङ्गितं करोति सूत्रं प्रति भैरवमिश्रवर्यः, अशनिभरा इति। मूले यदि सूत्रं पश्यामः, अशनिभरण्यरणयः पुंसि च, सम्यक्। सूत्रस्य प्रथमं पदं भवति अशनिभरण्यरणयः इति, प्रथमविभक्तेः बहुवचनान्तम् इदं भवति। पुंसि इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। सम्यक्। ततः अत्र विग्रहः द्रष्टव्यः। अशनिश्च भरणिश्च अरणिश्च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। कथयति पूर्वसूत्रापवादोऽयम्, अयं प्राक्तनं यत् सूत्रं वर्तते तस्य अयम् अपवादः भवति, अथवा इदं सूत्रम्। इयमयं वा अशनिः इत्युच्यते। इयम् अशनिः अथवा अयम् अशनिः इति तत्र उभयथापि प्रयोगः शक्यः इति भावः। अशनिः नाम वज्रः इति भवति। अश्नाति येन अशभोजने इति यः धातुः भवति, तस्मात् धातोः प्रकृते अर्ति सृधृ इत्यादि सूत्रद्वारा अनिप्रत्ययः भवति। नाम अनिप्रत्ययान्ताः एव एते सर्वेपि वर्तन्ते, तथापि नित्यस्त्रीलिङ्गता न भवति, पुल्लिङ्गे अपि एते शब्दाः भवन्ति इति भावः। सम्यक्। ततश्च अशनि भरणि अरणि इत्यपि अस्ति खलु। भरणि इत्यत्र भृधातोः अनिप्रत्ययः, अपि च अरणि इत्यत्र ऋधातोः अनिप्रत्ययः उक्तेन सूत्रेण एव, अर्तिसृधृ इत्यादि सूत्रमस्ति खलु। अतः अयं भरणिः, इयं भरणिः, अयम् अरणिः, इयम् अरणिः इत्यपि अन्यानि अपि उदाहरणानि अत्र द्रष्टव्यानि। अध्येता एकमेव उदाहरणं दृष्ट्वा अन्यानि अपि उदाहरणानि ऊहया साधयिष्यति इति सर्वाणि उदाहरणानि ग्रन्थकारेण नोक्तानि इति भावः। समीचीनम्। अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च अग्रिमं सूत्रं पठ्यते, दृश्यते, मिन्यतः इति। तत्र दोषः अस्ति, मिन्यन्तः इति। तत्र मध्ये नकारः लुप्तः अस्ति मम ग्रन्थे, मम पुस्तके। भवतां पुस्तके सम्यक् अस्ति चेत् क्लेशो नास्ति। मिन्यन्तः इत्यस्ति। तत्र सूत्रे एकमेव पदं भवति, प्रथमाविभक्तेः एकवचनान्तं, मिश्च निश्च मिनि। मिनि अन्ते यस्य सः मिन्यन्तः। सम्यक्। प्रथमाविभक्तेः एकवचनान्तम् इत्युक्तमेव, लिङ्गं स्त्री इति अधिकारद्वयमत्र अनुवर्तते। सूत्रस्य कः अर्थः इति चेत् मूले द्रष्टव्यं, मिप्रत्ययान्तः निप्रत्ययान्तश्च धातुः स्त्रियां स्यात् इत्यस्ति। तत्र उदाह्रियते भूमिः इति खलु। तत्र व्याख्याता कथयति, नियोमिः इत्यतः मिः इति अनुवर्त्य
विहितः भुवः कितिति निप्रत्ययः। एवं खलु भूधातोः मिप्रत्ययः नाम औणादिकीं व्यवस्थां स्मारयन् अस्ति। भुवः कितिति चतुर्थे पादे औणादिषु अस्माभिः सूत्रं पठितं, तेन निप्रत्ययः भवति भूमिः। सम्यक्। ततश्च निप्रत्ययान्तस्य उदाहरणं कथयति ग्लानिः। तत्र व्याख्याता कथयति वहि श्री श्रूयु दुग्लाहात्वरिभ्यः हात्वरिभ्यः नित् इति निः, एतेन निप्रत्ययः भवति। अतः तदेव धातोः आत्वं भवति ग्लानि ग्लानि इति सिद्ध्यति। इदमपि स्त्रीलिङ्गे भवति शब्दस्वरूपं निप्रत्ययान्तत्वात् इति भावः। व्याख्याता कथयति वह्न्यादिशब्दानां निप्रत्ययान्तत्वेन स्त्रीत्वे प्राप्ते आह। सम्यक्। किं तत्र सूत्रमस्ति अग्रे वह्नि वृषणि, तर्हि एतादृशमपि नाम उत्सर्गापवादव्यवस्थां तु वयं सर्वत्र पठन्तः स्मः एव खलु। अतः उत्सर्गापवादव्यवस्था अत्रापि अस्माभिः बुद्धौ स्थापनीया। स्त्रीलिङ्गम् अस्ति, अतः कथमत्र पुल्लिङ्गशब्दः व्याख्यातः, पुल्लिङ्गशब्दः उच्यमानः अस्ति इति न। यतः उत्सर्गापवादव्यवस्थया शास्त्रम् अस्माकं प्रचलति, शब्दाः च अन्वाख्यायन्ते इति वयं जानीमः। सूत्रमस्ति अग्रे वह्निवृष्णवग्नयः पुंसि इत्यस्ति। तत्र वह्निवृष्णवग्नयः तथा नास्ति, वह्निवृष्णवग्नयः इति न, वह्निवृष्ण्यग्नयः इति यण अस्ति तत्र। अतः व इति यः जातः अस्ति तस्य स्थाने वयं य इति कुर्मः सूत्रे। यदि भवतां पुस्तके सः दोषः, यदि सः दोषः भवत्पुस्तके नास्ति तर्हि तु क्लेशः नास्ति। तत्र वह्निवृष्ण्यग्नयः इति प्रथमाविभक्तेः बहुवचनान्तं भवति। पुंसि इति सप्तमीविभक्तेः एकवचनान्तं भवति। समीचीनम्। ततः विग्रहः वह्निश्च वृष्णिश्च अग्निश्च एतेषाम् इतरेतरयोगद्वन्द्वः भवति। सम्यक्। पुंसि इति सप्तमी विभक्ते एकवचनमिति उक्तमेव कथयति पूर्वस्यापवादः इत्यस्ति। तर्हि तत्र निप्रत्ययान्तः यः वह्निशब्दः अस्ति, वृष्णिशब्दः अस्ति, अग्नि इति च शब्दः वर्तते, सः स्त्रीलिङ्गे न भवति परन्तु पुल्लिङ्गे भवति इति भावः। वह्निशब्दे तत्र वः प्रापण इति धातोः वहि श्रीसुरु इत्यादि उणादिसूत्रेण निप्रत्ययः भवति, वह्नि इति सिद्ध्यति। मिन्यन्तः इत्यनेन नित्यस्त्रीत्वं प्राप्तं परन्तु तस्य बाधः एतेन सूत्रेण क्रियते, अतः पुल्लिङ्गे अयं शब्दः भवति। वृष्णिशब्दविषये व्याख्याता कथयति वृष्णिः श्रीवृषिभ्यां कित् इति निः। वृषशब्दात् निप्रत्ययः भवति, णत्वं च भवति वृष्णि। मिन्यन्तः इत्यनेन नित्यस्त्रीत्वं प्राप्तं परन्तु वह्निवृष्ण्यग्नयः पुंसि इत्यनेन तत्र स्त्रीत्वस्य निषेधः क्रियते। एवमेव अग्निशब्दः अपि तत्र अस्ति। तत्र व्याख्याता कथयति अङ्गेर्नलोपश्च इति निः इत्यस्ति। अतः अगि गत्यर्थकः यः धातुः भवति नुं भवति, तस्य अङ्ग इत्येतस्मात् अङ्गेर्नलोपश्च इत्यनेन निप्रत्ययः भवति, धातोः नकारस्य च लोपः भवति, अग्नि इति शब्दः सिद्धः भवति। एते शब्दाः उणादिसम्बद्धाः सर्वेपि अस्माभिः पूर्वं साधिताः वर्तन्ते। समीचीनम्। अतः मिन्यन्तः इत्यनेन नित्यतया स्त्रीत्वं यत् प्राप्तं तस्य निषेधः प्रकृतसूत्रेण क्रियते इति भावः। सम्यक्। ततः अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रमिदानीं पठनीयं वर्तते। श्रोणियोन्यु इति व्याख्याता इङ्गितं करोति। मूले वयं पश्यामः श्रोणियोन्यूर्मयः पुंसि च इति तत्र सूत्रं भवति। श्रोणियोन्यूर्मयः इति प्रथमं पदं प्रथमाविभक्तेः एकवचनान्तं नैव
बहुवचनान्तं भवति। पुंसि इति सप्तमी विभक्तेः एकवचनान्तं भवति खलु। च इति तु अव्ययं भवति। ततः अत्र विग्रहं पश्यामश्चेत् श्रोणिश्च योनिश्च ऊर्मिश्च एतेषाम् इतरेतरयोः द्वन्द्वः भवति। पुंसि इति सप्तम्यन्तं, च इति तु अव्ययपदं भवति। तर्हि प्रकृते एते सर्वेपि अत्र शब्दद्वयं वर्तते निप्रत्ययान्तं, श्रोणि अपि च योनि, एवं खलु। अपि च ऊर्मि इति शब्दः अन्यः कश्चन वर्तते। एते त्रयः स्त्रीलिङ्गे अपि भवन्ति, पुल्लिङ्गे अपि भवन्ति। पुंसि इति ग्रहणम् अत्र कृतं वर्तते। च ग्रहणसामर्थ्यात् प्रकृते स्त्रीत्वमपि भवति इति अवगन्तव्यम्। अतः एव तत्र मूले एकम् उदाहरणं दत्तम्। इयम् अयं वा श्रोणिः इति उच्यते। सम्यक्। श्रोणिः इति नितम्बस्यापि पर्यायशब्दः भवति। उपजघनस्थलविशेषः भाषान्तरे कूल्ः इति वदन्ति, तस्यापि नाम तदर्थे अपि श्रोणिशब्दः प्रयुज्यते। प्रकृते तदेव शुश्रवण इति धातोः वहिषि इत्यादि धातोः इति सूत्रद्वारा निप्रत्ययः भवति, धातोः गुणः भवति। तत्र मिन्यन्तः इत्यनेन सूत्रेण अत्रापि नित्यतया स्त्रीत्वं प्राप्तं भवति, परन्तु श्रोणियोन्यूर्मयः पुंसि च इत्यनेन अत्र विकल्पेन पुंस्त्वं भवति, पक्षे स्त्रीत्वमपि भवति इति अस्ति। अतः एव तत्र इयमयं वा इत्युक्तं, नाम इयं श्रोणिः इत्यपि वक्तुं शक्यते, अयं श्रोणिः इत्यपि वक्तुं शक्यते। योनिः इति भगशब्दस्य पर्यायशब्दः भवति। तत्र यु इति शब्द इति धातोः तत्र तत्र वहिषिसृ इत्यादि उणादिसूत्रेण निप्रत्ययः भवति। तदेव व्याख्याता कथयन्नस्ति। वहिषि इति निः, अतः यु नि, धातोः गुणः यो नि, अतः अयं योनिः, इयं योनिः इति उभयथापि योनिशब्दः भवति। ऊर्मि इति अन्तिमः शब्दः पठितः खलु। अयम् ऊर्मिः, इयम् ऊर्मिः, अर्ते रुच्चा इति निः इति अस्ति। ऋगतौ धातोः तत्र मि प्रत्ययः, धातोः च ऊकारादेशः भवति। अत्रापि मिन्यन्तः इत्यनेन सूत्रेण स्त्रीलिङ्गता या प्राप्ता भवति सा अत्र विकल्प्यते। अत्र पुल्लिङ्गमपि भवति, स्त्रीलिङ्गमपि भवति इति भावः। सम्यक्। इति एतत् सूत्रगतः विशेषः भवति। अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमं सूत्रं त्यक्तवान् अस्ति, नाम सः न व्याख्यातवान्, वयं पठामः। क्तिन्नन्तः इत्यस्ति, स्पष्टं कृतिरित्यादि इति। सम्यक्। अष्टाध्याय्यामपि उक्तम् अस्ति खलु, स्त्रियां क्तिन्, परन्तु तेन प्रत्ययविधानमपि क्रियते। लिङ्गव्यवस्था तु उक्ता एव, प्रत्ययविधानमपि क्रियते। मूले उक्तवान् खलु स्पष्टं, नाम स्पष्टमस्ति, सूत्रार्थः कर्तव्यः इति नास्ति। कृतिरित्यादि आदिशब्देन तत्र प्राप्तिः, मतिगतिविभक्तिः एते अन्येपि शब्दाः गृहीतुं शक्यन्ते। मतिः, गतिः, विभक्तिः, प्राप्तिः, कृतिः, भृतिः, पक्तिः, एवं खलु। अतः स्त्रीलिङ्गे अयं शब्दः भवति। क्तिन् अन्ते यस्य सः क्तिन्नन्तः, सूत्रे एकमेव पदं भवति। बहुव्रीहि समासः च तत्र भवति इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते, ईकारान्तश्च इति। ईकारान्तः इति प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र
स्त्री इति अधिकारः तु लभ्यते एव। व्याख्याता कथयति अत्र ईकारः प्रत्ययः एव पूर्वोत्तरसाहचर्यात्। नाम पूर्वं तत्र तिङन्तः इत्युक्तं खलु। तिङ्कः प्रत्ययः, अग्रे च ऊङामन्तस्य इति वक्ष्यते। तत्र ऊङ् अपि प्रत्ययः, आवन्त आप् अपि प्रत्ययः वर्तते। अतः प्रकृते ई नाम इति प्रत्ययः एव गृह्यते। सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम्। अतः सहचरः अत्र प्रत्ययधर्मः यः वर्तते स एव इ इत्येतस्य अपि ग्राह्यः इति भावः। सम्यक्। ई प्रत्ययान्तः स्त्री स्यात्, अतः अयमर्थः लभ्यते। लक्ष्मीरिति इति उच्यते। अत्र लक्षेर्मुठ् च इति सूत्रे अवितृस्तृतन्त्रिभ्य ईः इत्यतः ईः अनुवृत्त्या तेनेकारः प्रत्ययः। नाम ई इत्यस्य अनुवृत्तिकारणात् प्रकृते लक्षेर्मुठ् च इत्यनेन ई इति प्रत्ययः भवति इति भावः। वस्तुतः अनुवृत्त्या ईकारः प्रत्ययः इति उच्यते चेत् वाक्यस्य स्वरूपं रक्षितं भवति। अनुवृत्त्या तेन ईकारः प्रत्ययः। अनुवृत्त्या नाम एतादृश अनुवृत्त्या द्यालम्बनेन ईकारः प्रत्ययः इति अध्याहारद्वारा वाक्यस्य पूर्तिः अथवा अवगमनं कर्तव्यं भवति। ईषत् क्लेशाय भवति अन्वयः। व्याख्यातुः वचनविषये कथयन्नस्मि, व्याख्यातुः वाक्यविषये कथयन्नस्मि। अस्तु, तर्हि लक्ष्मीः इति सिद्धं खलु। लक्ष ई मुडागमश्च तस्य लक्ष मी ईकारप्रत्ययान्तता वर्तते, अतः स्त्रीलिङ्गत्वं भवति। सम्यक्। अग्रे कथयति एवम् अव्यादिधातुभ्यः ईकारप्रत्ययेऽपि स्त्रीत्वम् इति कथयति। सम्यक्। तत्र अवी, तन्त्री, तरी, धी, ह्री, श्री एवं खलु। एते शब्दाः ईकारान्ताः ई प्रत्ययान्ताः सर्वे वर्तन्ते। अतः तेषामपि ईकारप्रत्ययान्तत्वात् ईकारान्तश्च इत्यनेन स्त्रीलिङ्गता बोद्धव्या। तेषां शब्दानां विषये अपि कथयन्नस्ति। तद्यथा अवीर्नारी रजस्वला। अवी शब्दस्य अवीः इति रजस्वलार्थे भवति इति भावः। ततः तन्त्रीः एवं खलु। तन्त्री नैव तरी इति अस्ति। तरीर्नौ स्तरीधूमः। नौकार्थे तरी शब्दः, धूमार्थे स्तरी शब्दः ई प्रत्ययान्तः भवति। तन्त्रीर्वीणादेर्गुणः। तन्त्री इति वीणादेः गुणविशेषे अर्थे प्रयुज्यते, सोऽपि शब्दः स्त्रीलिङ्गे भवति। अग्रे कथयति न च यापोः किद्वे च इति सूत्रविहिते इति सूत्रेण विहित ईकारान्तस्यापि स्त्रीत्वापत्तिः इति वाच्यं। पुंस्त्वाधिकारोक्तेन योपधः पोपधः इत्याभ्यां परत्वात् बाधात् अग्रे पठिष्यते। यूप इत्यादौ प्रथमस्य, समय इत्यादौ द्वितीयस्य चारितार्थ्यात्। एवञ्च पपीयै शब्दयोः पुंस्त्वेपि नक्षतिः। नाम पुंस्त्वं तत्र भवति, तदग्रे प्रतिपादयिष्यते। तदिदं सर्वम् इतोपि विस्तरेण यदा वयं पुंलिङ्गाधिकारे योपधः पोपधः इत्येतत् सूत्रद्वयं पठिष्यामः तत्र स्फुटीभविष्यति। समीचीनम्। अग्रे अग्रिमसूत्रम् अधुना पठामः। दशमे सूत्रे एतावानेव विशेषः अभूत्। मूले व्याख्यायाञ्च सूत्रं दृश्यते ऊङाबन्तश्च इति। तत्र ऊञ् च आप् च ऊङापौ। ऊङापौ अन्ते यस्य सः ऊङाबन्तः। प्रथमाविभक्तेः एकवचनान्तमिदं पदं भवति। च इति अव्ययपदं भवति। लिङ्गं स्त्री इति अधिकारद्वयमत्र अनुवर्तते एव। किं कथयति व्याख्याता
ऊमुतः इत्यूम् आवग्रहणेन टाप् डाप् चापां ग्रहणम् इति। कुरूः विद्या इत्यस्ति। कुरु इति उकारान्तः यः शब्दः ततः स्त्रीत्वविवक्षायाम् ऊमुतः इत्यनेन ऊम् प्रत्ययः भवति। समीचीनम्। अतः कुरूः इति अत्र सिद्धं भवति। ततश्च आवन्तः विद्या इति शब्दः भवति। विद्या इति शब्दं यदि पश्यामः तर्हि अत्र संज्ञायां समजनिषदनिपतेति इत्यादि सूत्रद्वारा क्यप् प्रत्ययः भवति विदधातोः विद्या, ततः अदन्तलक्षणे टापि सति विद्या इति सिद्ध्यति। अतः स्त्रीलिङ्गे इदं च शब्दः अयं च शब्दः भवति आवन्तत्वात्। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। तत्र इवन्तमेकाक्षरम् इति मूले व्याख्यायां च सूत्रं दृश्यते। तत्र इवन्तम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। एकाक्षरम् इति अपि प्रथमाविभक्तेः एकवचनान्तं भवति। ई च ऊ च यू इमन्तमित्यस्य विग्रहः कथम् अवगन्तव्यः। ई च ईश्च ऊश्च यू तौ अन्ते यस्य तद् इवन्तम्। अत्र इतरेतरयोगद्वन्द्वगर्भः बहुव्रीहिः भवति। एकञ्च तदक्षरञ्च एकाक्षरम् अत्र कर्मधारयः भवति। सम्यक्। तर्हि कः सूत्रार्थः इति चेत् एकाक्षरः ईकारान्तः ऊकारान्तश्च यः शब्दः सः अपि स्त्रीलिङ्गे भवति इति भावः। व्याख्याता कथयति ईकारोत्तरप्रत्ययः ऊकारसाहचर्यात्। एवं खलु, नाम ईकारः अपि अत्र प्रत्ययः एव गृह्यते ऊ इत्येतस्य साहचर्यकारणात् इति कथयति। ईकारोऽपि अपि च ऊकारोऽपि अत्र द्वावपि प्रत्ययौ विवक्षितौ इति भावः। सम्यक्। तर्हि अत्र उदाह्रियते श्रीः भूः। श्रीः इत्यत्र श्रयति हरिम् इति विग्रहे श्रियसेवायाम् इति धातोः औणादिकं सूत्रं पूर्वं पठितं खलु। क्विवचि प्रच्छायतस्तु कट प्रूजुषीणां दीर्घो सम्प्रसारणं च द्वितीयपादे। एतेन क्विप् प्रत्ययः भवति, सम्प्रसारणस्य अभावः भवति, धातोः इकारस्य च दीर्घः भवति। वस्तुतः ईकारः अत्र प्रत्ययः इति उच्यमानं वर्तते खलु व्याख्यात्र। ईकारोत्तर प्रत्ययः ऊकारसाहचर्यात् तत् न युज्यते खलु। यतः श्री इत्यत्र इकारस्य दीर्घः भवति। यतः अस्मात् तु क्विप् प्रत्ययः विहितः भवति, औणादिकेन अत्र दीर्घः भवति। प्रत्ययस्तु तत्र क्विप् वर्तते। अपि च ई प्रत्ययान्तता एव तत्र यदि स्यात् तर्हि तु तत्र ईकारान्तश्च इत्यनेनैव खलु सिद्धिः स्यात्। अतः व्याख्यातुः एषा पङ्क्तिः चिन्तनीया इति मम भाति। ईकारोत्तरप्रत्ययः ऊकारसाहचर्यात् इति यदुक्तवान् सः। सम्यक्। अतः प्रत्ययः चेत् ईकारान्तश्च इत्यनेनैव खलु सिद्धिः भवति स्म। अतः अप्रत्ययस्यापि ईवर्णयुक्तस्य एकाक्षरभूतस्य स्त्रीलिङ्गता भवतु, तदर्थं खलु सूत्रारम्भः इति चिन्तयामि। भूः इति अस्ति। अत्र भू इति धातोः अन्येभ्यो दृश्यन्ते इति क्विप् भवति, तत्र सर्वलोपः भवति। भू इति अवशिष्यते प्रकृतसूत्रद्वारा। प्रकृते नाम अत्र भू इति ऊकारः प्रत्ययः नास्ति। अतः इवन्तमेकाक्षरम् इत्यनेन नित्यस्त्रीलिङ्गता भवति। सम्यक्। अग्रे कथयति एकाक्षरं किं पृथुश्रीः इति। सम्यक्। अत्र पृथुः श्रीः यस्य सः पृथुश्री इति विग्रहः भवति। तर्हि समस्तपदे निवेशकारणात् एकाक्षरता अत्र न भवति। यद्यपि पदैकदेशभूतस्य श्री इत्येतस्य तु एकाक्षरता वर्तते एव, परन्तु समस्तपदे निवेशकारणात् अस्य एकाक्षरता न भवति
इति कृत्वा प्रकृते स्त्रीलिङ्गता न भवति इत्युच्यते। अपि तु विशेष्यनिघ्नता एव भवति, यद्यपि बहुव्रीहौ विशेष्यनिघ्नता तु प्रसिद्धा अस्ति एव खलु। अतः स्त्रीलिङ्गे एव यदि पृथु श्रीः क्वचित् वर्तते तर्हि तु तदापि अन्यपदार्थप्रधानत्वात् पृथुश्रीः इति स्त्रीलिङ्गे एव खलु भविष्यति। पृथुः श्रीः यस्याः इति यदि वदामः, अतः एकाक्षरग्रहणं सूत्रे तत्रापि चिन्तनं कर्तव्यम् इति चिन्तयामि। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रारहन्ति चणिरगुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च लिङ्गानुशासने स्त्र्यधिकारस्यास्य अस्माकं क्रमे तत्र प्रथम एष पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।